हाँ स्टार्ट। नमो नमः। संस्कृत भारती पश्चिम महाराष्ट्र प्रांततः अहम अंजलि लेले सर्वेभ्यः संस्कृत अनुरागिणेभ्यः स्वागतं व्याहरामि। कार्यक्रमस्य आरम्भः भारतमातुः पूजनेन भविष्यति। तदनन्तरं डॉक्टर रामचंद्र शिधे महोदयः प्रास्ताविक भाषणं करिष्यति। तदनन्तरं कल्पना भोपळे भगिनी गीता ध्यान श्लोक पठनं करिष्यति। अनन्तरं वयं श्री शिरीष महोदयं शृणुमः। प्रथमं भारत मातुः पूजनम्। विप्रज्वलनं कुर्मः। ओम असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ओम शांति शांति शांति। भारत माता पूजनं कुर्मः। जयोस्तुते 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 श्री महन मंगले शिवास्पदे शुभदे स्वतंत्रते भगवती त्वामहं यशोयुतां वंदे वंदे मातरम। वगैरे सगळं काढले आपला म्हणजे आता आज सकाळी डॉक्टर काय म्हणले याचं 5 दिवसाचे इंजेक्शनचा कोर्स आपण करू म्हणजे अजून आम्हाला हरिओम हरिओम। अंजलि भगिनी आरंभं करोतु रामचंद्र महोदय। श्रूयते न? न श्रूयते। सर्वेभ्यो नमो नमः। नमो नमः आचार्य। सर्वेषां संस्कृत किंचित् उच्चैः वदतु। न श्रूयते वा? श्रूयते न श्रूयते श्रूयते। अंजलि भगिनी सम्यक् श्रूयते। सम्यक् श्रूयते। अस्तु अस्तु किंचित् अंतर्जाल समस्या स्यात्। अस्तु सर्वेभ्यो नमो नमः। सर्वेषां संस्कृतरागिणां संस्कृतिरागिणां गीतारागिणां गीताध्येतॄणां अनुवर्तन वर्ग छात्राणां शिक्षकाणां सर्वेषां हार्दं स्वागतम्। साक्षात् भगवतः श्रीकृष्णस्य मुखात् आगतां भगवद्गीतां ज्ञातुम् अवगन्तुं च सर्वे इच्छन्ति एव। सर्वेषां मनस्सु गीता विषये अतीव आदरभावः अस्ति, श्रद्धाभावः अपि अस्ति। बहवः जनाः नियमित रूपेण गीतायाः पठनं कुर्वन्ति, केचन कंठस्थी कुर्वन्ति, किन्तु गीता केवलं पठनस्य वा कंठस्थीकरणस्य विषयः नास्ति, अपितु गीता दैनन्दिन व्यवहारे आचरणीया, स्वस्य जीवने आचरणे दृश्येत।
एतदपि सर्वे जानन्ति वदन्ति अपि, किन्तु किं करणीयं? गीता तु संस्कृते अस्ति, कथं ज्ञातुं शक्यते? यदि ज्ञातुमेव न शक्यते तर्हि आचरणे कथम् आनीयते? अतः एव एतस्य कार्यक्रमस्य प्रयोजनम्। इदानीं वयं सर्वे सरलसंस्कृतं तु जानीमः, तेन सरलसंस्कृतेन प्रतिमासं एकस्य अध्यायस्य साररूपेण प्रतिमासम् एकवारं वयं अभ्यासं कुर्मः। तत्र तेन किं भवति? वयं गीतायाः विषये साररूपेण सरलसंस्कृतेन एव, अनुवादेन न, मराठ्यां वा न, संस्कृतेन एव ज्ञातुं शक्ष्यामः। पुनः एतस्य उपक्रमस्य अन्यः अपि एकः उपयोगः अस्ति। एषः उपक्रमः अस्माकं प्रमुखम् उद्दिष्टं प्रति अपि नयति। किमस्ति अस्माकम् उद्दिष्टं? संस्कृतभाषा धाराप्रवाहेण अस्माकं मुखे व्यवस्थिता भवेत्, अस्माकं नित्यव्यवहारे भवेत्, अस्माकं संस्कृतस्य रक्षणं वर्धनं च भवेत्। सर्वेषां जनानां मुखे सरलसंस्कृतं भूत्वा पुनः एकवारं संस्कृत व्यवहारभाषा भवेत्, राष्ट्रभाषा भवेत् इति अस्माकम् उद्दिष्टं। तदर्थमेव सर्वे वयं कार्यं कुर्मः कार्यकर्तारः। तर्हि तदर्थमपि ईदृशः कार्यक्रमः आयोजिताः भवन्ति। तर्हि एतत् उद्दिष्टमपि सफलं भवेत्। अतः एषः कार्यक्रमः अस्ति। तर्हि सरलसंस्कृतेन अध्यायस्य साररूपेण अस्माकं ज्ञापनं कर्तुम् अस्मासु उपस्थितः अस्ति श्री शिरीषराव बेडसगांवकर महोदयः। अहं महोदयस्य आदौ स्वागतं करोमि। महोदयस्य अल्पं परिचयं कारयामि। शिरीषराव बेडसगांवकर महोदयः मूलतः कोल्हापुरतः अस्ति। गत 40 वर्षेभ्यः महोदयः राष्ट्रीय सेवक संघस्य पूर्णकालिक प्रचारकः अपि अस्ति। संस्कृत भारत्याः महाराष्ट्र, गोवा, गुजरात प्रान्तानां क्षेत्र संगठन मंत्री रूपेण महोदयः 10 वर्षाणि यावत् कार्यं कृतवान्। अधुना अखिल भारतीय प्रचार प्रमुख रूपेण कार्यरतः अस्ति। भगवद्गीतायां 6ष्ठोऽध्याये यथा वर्णितमस्ति, प्रथमे एव श्लोके अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्यासी च योगी च न निरग्निर्न चाक्रियः। तथैव महोदयः कर्मयोगी सन्यासी अस्ति। महोदयेन स्वस्य पूर्णं जीवनं संघकार्यार्थे तथा च संस्कृतस्य रक्षणाय समर्पितमस्ति। निरन्तरं संस्कृतेः रक्षणाय, संस्कृतस्य रक्षणकार्ये महोदयः कार्यरतः अस्ति। अग्रे अपि द्वितीय अध्याये कर्मयोगस्य वर्णनं भगवान् करोति, भगवता कृतम् अस्ति। तथा तत्र भगवान् किं वदति? कर्मयोगः कः इति विषये वदति। पुनः अग्रे तृतीय अध्याये अपि स्वस्य उदाहरणेन तथा जनकादयानाम् उदाहरणानि कथयति। यदा कर्मयोगिनां परिभाषा कथम् इति विषये यदि वयं कर्मयोगं विषये वदति, अनन्तरं कर्मयोगस्य परिभाषा का, कर्मयोगी कथं दृश्यते इति प्रश्नः अर्जुनस्य आसीत्। तदा स्वस्यापि उदाहरणं तृतीय अध्याये ददाति। पुनः तत्र जनकादयानाम् उदाहरणम् अपि दत्वा वदति। किन्तु तानि सर्वाणि तत्र वयं ज्ञातुं शक्नुमः गीतायां कि तत्र भगवान् स्वयं उदाहरणानि ददाति। किन्तु तत्तु तानि सर्वाणि उदाहरणानि अस्माकं साक्षात् पुरतः तु न सन्ति, वयं द्रष्टुं न शक्नुमः। जनकां वा ते तु सर्वे पुरातनाः। किन्तु अत्र तु कर्मयोगिनः उदाहरणम् अस्माकं साक्षात् पुरतः एव अस्ति महोदयस्य रूपेण। तर्हि कोऽपि इदानीं पृच्छति
कर्मयोगी कथम अस्ति तस्य का परिभाषा इति तर्हि अहम् अनुक्षणं वक्तुं शक्नोमि कर्मयोगी कथम अस्ति महोदयमेव पश्यतु तर्हि महोदयस्य मुखात् वयं गीतासारं शृणुमः। अहं भाग्यवान् अस्मि, अंजलि भगिनी अपि भाग्यवती अस्ति। वयं तु महोदय अस्मान् पाठितवान्, तर्हि अस्माकम् अहो भाग्यं महोदयात् वयं सर्वे अध्ययनं कृतवन्तः। तर्हि सर्वे उत्सुकाः महोदयं श्रोतुं। तर्हि अहम् इदानीं अत्रैव स्थगयामि। एतत् उद्दिष्टं सफलं भवेत् इति आशां कृत्वा अहम् अत्र मम प्रास्ताविकं समापयामि। तर्हि अहं केवलं महोदयं वयं शृणुमः। तत्पूर्वं यथा अंजलि भगिनी उक्तवती स्तोत्र पठनेन प्रारम्भः भवेत्, अनन्तरं वयं साक्षात् महोदयं शृणुमः। धन्यवादः। सर्वेभ्यो नमो नमः। हरि ओम्। हरि ओम्। श्रूयते? ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमय प्रदीपः। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः। पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटन् नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितम्। लोके सज्जन षट्पदैर्हरः पेपीयमानं मुदा भूयाद् भारत पंकजं कलिमल प्रध्वंसि न श्रेयसे। मूकं करोति वाचालं पंगुल्लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। हरि ओम्। धन्यवादाः कल्पना भगिनी। धन्यवादः। नमो नमः शिरीष महोदय। वयं सर्वे भवन्तं श्रोतुम् उत्सुकाः। नमस्कारः, सर्वेभ्यः नमस्कारः। रामचंद्र महोदयः अति स्नेहेन मम अतिशयोक्तिपूर्णं परिचयं कारितवान्। तस्य अर्थम् एवम् अहम् अवगच्छामि
यत् तादृशः अहं भवेयम् इति तस्य इच्छा अस्ति, अहं तथा प्रयत्नं करोमि। अहं जानामि यद् गीता महात्म्यं वयं सर्वे जानीमः। गीता महात्म्यं तस्य विवरणं कर्तुम् अहं तथा अक्षमः। महोदय उक्तवान् अहं पाठितवान् इति न, वयं सर्वे मिलित्वा अध्ययनं कृतवन्तः, तावदेव तस्य अर्थः। परन्तु एतेषां मम मित्राणाम् आग्रहेण अहम् एतादृशं साहसं कर्तुम् उद्युक्तः अस्मि। तदर्थम् अहं क्षमां याचे। भगवद्गीता महाभारतस्य कश्चन भागः, वयं सर्वे जानीमः। महाभारते कौरव-पाण्डवानां कथा अस्ति। कौरव-पाण्डवयोः युद्धं भवति। युद्धस्य आरम्भे एव भीष्मपर्वणि एषा भगवद्गीता कथिता अस्ति। भगवद्गीतायाः स्वरूपम् एतादृशमस्ति यत् एषः कृष्ण तथा अर्जुन द्वयोः संवादः अस्ति। युद्धस्य आरम्भे अर्जुनः पाण्डवपक्षीयः एषः सेनानी, प्रमुखसेनानी, सः एव हतप्रभः जातः, गलितगात्रः जातः। तस्य मनसि नैके प्रश्नाः उद्भूताः, कोलाहलः जातः। तेषां सर्वेषां प्रश्नानाम् उत्तराणि श्रीकृष्णः ददाति। तस्य समाधानं करोति, तं पुनः युद्धाय सज्जं करोति। एषा एव भगवद्गीता। अर्जुनस्य मनसि ये प्रश्नाः सन्ति, ते सर्वे प्रश्नाः अस्माकमपि सर्वेषां प्रश्नाः सन्ति। अधुना 5,000 वर्षानन्तरं कालः परिवर्तितः, तन्त्रविज्ञानमपि परिवर्तितं, बहु किमपि परिवर्तितम् अस्ति। तथापि मनुष्यस्य मनः तु समानमेव अस्ति। अतः अर्जुनस्य मनसि ये प्रश्नाः, ते बहूनां मनसि प्रश्नाः सन्ति। अतः एव अद्यापि भगवद्गीता सर्वेषाम् आकर्षणविषयः अस्ति। एपीजे अब्दुल कलाम सदृशः वैज्ञानिकः अपि भगवद्गीतां पठति इति तस्य चरित्रे वयं पठामः। लोकमान्य टिळक, महात्मा गान्धी तादृशाः राष्ट्रपुरुषाः अपि गीतायाः आधारेण एव स्वातन्त्र्य आन्दोलनार्थं जनान् प्रेरितवन्तः। अतः ते अपि गीताम् इच्छन्ति। सामान्यजनः अपि गीताम् इच्छन्ति। महाराष्ट्रे तु वयं पश्यामः, प्रतिग्रामं ये वारकरिणः सन्ति, ते अपि भगवद्गीतां पठितुम् इच्छन्ति, ज्ञातुम् इच्छन्ति। भगवद्गीता अतः सर्वेषां कृते अतीव उपयुक्तः ग्रन्थः अस्ति। अतः गीतायाः भाषान्तरणं न केवलं भारते सर्वासु भाषासु, विश्वे अपि नैकासु भाषासु जातः। विश्वे अपि एषः विश्वमान्यः ग्रन्थः अस्ति। लघुग्रन्थः, केवलं 700 श्लोकानां। युतकस्य कोशे अपि वयं गीतां स्थापयितुं शक्नुमः। एतादृशः एषः लघुग्रन्थः, परन्तु तस्य माहात्म्यम् एतादृशं विलक्षणम् अस्ति। लोकमान्य टिळक महोदयः
भगवद्गीता कर्मयोगशास्त्रमिति वदति। तत्र निष्कामकर्मयोगः, कर्म कथं करणीयं, किं करणीयं तद्विषये गीतायां मुख्यः उपदेशः इति लोकमान्य टिळकानां कथनम्। महात्मा गान्धी महोदय अनासक्ति योग इति भगवद्गीतायाः वर्णनम्। तर्हि कर्म यदा वयं कुर्मः तदा अस्माकं मनसि कः भावः भवेत्, अनासक्ति, आसक्तिः न भवेत्। तादृशी गीता अस्ति, तदर्थं गीता अस्ति। अतः कर्म कथं करणीयम् इति एव गीतायाः मुख्यः विषयः। भगवत्पादः आद्य शङ्कराचार्यः गीता तु गीताशास्त्रमेव अस्ति इति वदन्ति। ते वदन्ति, तैः लिखितमस्ति शङ्करभाष्ये, दीर्घकालेन प्रवर्धमाने अधर्मे जगतः स्थितिं परिपालयिषुः सः आदिकर्ता विष्णुः कृष्णः किल बभूव। सः लोकानुग्रहं कुर्वन् वैदिकं धर्मद्वयम् अर्जुनाय उपदिदेश। तं धर्मं भगवता यथोपदिष्टम् वेदव्यासः गीताख्यैः सप्तभिः श्लोकशतैः उपनिबबन्ध। तदिदं गीताशास्त्रम् समस्त वेदार्थ सार संग्रह भूतम। समस्त वेदानाम अर्थः यत्र वर्तते, सारः यत्र वर्तते, तादृशम् इदं गीताशास्त्रम्। अतः एतादृशी गीता, तस्य अध्ययनम् अस्माकं सर्वेषां कृते अतीव उपयुक्तमेव। भगवद्गीतायाः 18 अध्यायाः सन्ति। प्रत्येकम् अध्यायस्य अन्ते सङ्कल्पः उच्यते। तस्मिन् सङ्कल्पे गीतायाः वर्णनं कृतमस्ति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अमुक योगो नाम अमुक अध्यायः इति संकल्पः अस्ति। अत्र भगवद्गीतायाः वर्णनं श्रीमद्भगवद्गीता उपनिषत् ब्रह्मविद्या योगशास्त्रं पुनः श्रीकृष्णार्जुन संवादः एतैः शब्दैः गीतायाः वर्णनं कृतमस्ति। श्रीमद्भगवद्गीता एषा साक्षात् भगवता गीता अस्ति, ईश्वरेण कथिता गीता अस्ति। साक्षात् योगेश्वरः श्रीकृष्णः गीतां कथयति, ईश्वरेण एव एषा उपदेशः कथितः अस्ति इति तस्य महत्त्वम्। पुनः एतत् उपनिषत्, उपनिषदां सारः। उपनिषत् उपयोगनि योगस्तद इति धातु। तस्य अर्थः समीपं निस्सन्देहं प्रापयत्। कस्य समीपम्? ईश्वरस्य समीपं। समीपं निस्सन्देह ईश्वरं प्रति प्रापयत्। तादृशम् उपनिषत्। सर्वोपनिषदो गावो दोग्धा गोपाल नंदना पार्थो वत्स सुधीर्भोक्ता दुग्धं गीतामृतं महत् इति वर्णनमस्ति। सर्वोपनिषदो गाव, एषः गावः इत्युक्ते सर्व उपनिषत्। दोग्धा साक्षात् गोपाल नंदनः, सः एव दोहनं करोति। पुनः पार्था वत्स, सः कथं सुधीः अत्यंत धीमान्, सः गीतामृतं दुग्धं पिबति। एतादृशम् उपनिषत्। पुनः ब्रह्मविद्या, यया ब्रह्मज्ञानं भवति तादृशी एषा गीता अस्ति। ब्रह्मज्ञानं साक्षात् ईश्वरस्य ज्ञानं भवति। पुनः योगशास्त्रम्। योगः
येन ईश्वरेण युज्यते तत्शास्त्रम्। योगः इत्युक्ते युज धातु संयोजनं करोति। अतः भगवद्गीतायां ये अध्यायाः सन्ति तत्र भिन्नाः भिन्नाः योगाः सन्ति, ज्ञानयोगः, कर्मयोगः इत्यादयः। तत्र एषः प्रथम अध्यायः यस्य योगः अस्ति विषादयोगः, परन्तु अत्र योगशब्दस्य अर्थः कश्चन भिन्नः। विषादेन यदा योगः भवति तदा का स्थितिः भवति इति अत्र कथितम् अस्ति। यदा कश्चन जनः खिन्नः भवति, विषादयुक्तः भवति, विषादग्रस्तः भवति, तदा तस्य का स्थितिः, कीदृशी स्थितिः भवति, तस्य वर्णनम् अत्र अस्ति। अतः एषः विषाद, अर्जुनः अत्र विषादग्रस्तः जातः। आरम्भे तु विषादः तु भवति एव, दुःखं लभते, खिन्नता भवति, व्याकुलता भवति, आर्तता भवति, तादृशी अर्जुनस्य जाता। अतः एव सः वदति शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नः, अहं भवतः शिष्यः इति श्रीकृष्णं वदति स्म। भवतः शरणागतः, अतः भवान् माम् उपदिशतु, मार्गं दर्शयतु। तर्हि एतादृशी शरणागतावस्था तदा एव भवति यदा विषादग्रस्तता भवति। संसार तापेन तप्तः पीडितः जनः, आर्तः जनः एव ईश्वरं प्रति गन्तुम् इच्छति, ईश्वर शरणं गच्छति खलु। अतः विषादयोगः इति एतस्य एषः अर्थः अस्ति। पुनः एषः श्रीकृष्णार्जुनसंवादः। श्रीकृष्णः साक्षात् पूर्णपुरुषः, अर्जुनः साधकः अस्मादृशः। अतः पूर्णपुरुषसाधकयोः एषः संवादः अस्ति। अतः गीतायाः एतादृशं वर्णनम् अस्मिन् सङ्कल्पे बहु सम्यक् कृतमस्ति। अनेन ज्ञायते यत् आत्मज्ञानं प्राप्तुम्, ईश्वरं प्राप्तुम्, आत्मज्ञानं प्राप्तुं यः इच्छति तस्मै तस्य अद्वितीयः उपायः दर्शनीयः इति गीतायाः उद्देश्यः अस्ति। गीता तदर्थमेव कथयति यत् आत्मज्ञानस्य उत्तमः अद्वितीयः उपायः कः। तर्हि सः एव उपायः अत्र दर्शितः अस्ति। अतः गीतायाः एतादृशं महात्म्यम् अस्ति। अत्र साक्षात् कौरव-पाण्डवानां युद्धमस्ति आरम्भे। अत्र कौरव-पाण्डव इति शब्दयोः अपि भिन्नप्रकारेण अर्थः भवितुमर्हति। कौरव, कुरु, कुरु कुरु इति धातुः, तत्र ततः कौरव इति पदं। कुरु करोति, कर्म, कर्मासक्ताः जनाः ते कौरवाः। पाण्डवाः, पंडा इति पदस्य अर्थः अस्ति बुद्धि। तर्हि पंडातः पाण्डवाः, ये बुद्धिमन्तः जनाः सन्ति, सात्विकाः जनाः सन्ति, ज्ञानवन्तः सन्ति, ते पाण्डवाः। अतः कर्मासक्तजनाः तथा ज्ञानवन्तः जनाः, एतयोर्मध्ये एतद् युद्धमस्ति। एवं यदि वयं चिन्तयामः तर्हि अवगच्छामः यत् प्रत्येकं जनस्य अन्तःकरणे एतादृशं कौरव-पाण्डवयोः युद्धं प्रवर्तमानम् अस्ति। एतादृशम् एतत् युद्धं यदि वयं पश्यामः तर्हि एतदेकं रूपकम् अपि भवितुमर्हति। अत्र अस्ति आरम्भे धृतराष्ट्र, प्रथमः श्लोकः प्रथम अध्यायस्य अस्ति।
धृतराष्ट्रस्य भगवद्गीतायाम् एकः एव श्लोकः अस्ति धृतराष्ट्रस्य। धर्मक्षेत्रे कुरुक्षेत्रे समवेता युयोत्सवः मामकाः पाण्डवाश्चैव किम कुर्वत संजय। संजयं पृच्छति धृतराष्ट्रः यत् अस्मिन् कुरुक्षेत्रे कर्मसागरे भवसागरे इति अपि अर्थः भवितुमर्हति। तर्हि एते मम मामकाः मदीयाः कौरवाः तथा पण्डोः पुत्राः। अत्र ममत्वम् अस्ति, अन्येषां विषये एते अन्ये इति भावः अस्ति। तथा मामकाः पाण्डवाः किम् अकुर्वत इति चिन्ताकुलः धृतराष्ट्रः पृच्छति। एषः चिन्तितः चिन्तामग्नः धृतराष्ट्रः, तस्य भावः चिन्ताकुलः अस्ति। किमर्थं चिन्ताकुलः? तर्हि एषः धृतराष्ट्रः अस्ति येन राष्ट्रं धृतमस्ति। स्वकीयं राष्ट्रमपि धृतमस्ति, पुनः यत् स्वकीयं नास्ति अन्येषाम् अस्ति। वस्तुतः पाण्डुः तु ज्येष्ठः, अतः तद् राज्यं पाण्डुपुत्राणाम् आसीत्, परन्तु तेषामपि राज्यं येन निगृहीतं धृतम्। अतः एषः धृतराष्ट्रः। अन्ये सन्ति हृतराष्ट्रः, येषां राज्यं ऋतमस्ति अपहृतमस्ति, ते पाण्डवाः। अतः धृतराष्ट्र हृतराष्ट्रयोः एषः सङ्घर्षः अस्ति। धृतराष्ट्रस्य एतद् भयमस्ति यत् मया यद् निगृहीतम् एतत् राष्ट्रं मम हस्तात् गच्छति किम् इति भयेन सः व्याकुलः अस्ति। अतः चिन्तितः अस्ति। पुनः सः अन्धः अस्ति। चर्मचक्षुभ्यां तु अन्धः आसीत् एव सः, परन्तु बलं सम्पत् तथा शासनम् इति एतेषां मदेन सः मत्तः अस्ति। अतः एषः मदमत्तः धर्म अधर्म नीति अनीति न्यायः अन्यायः कर्तव्यम् अकर्तव्यं युक्तं किम् अयुक्तं किम् इति भेदयोः इति एतयोः भेदं सः अवगच्छति। न अवगच्छति इति न, परन्तु तदनुसारं व्यवहारं कर्तुं सः अक्षमः अस्ति। अतः अन्धः। विवेकचक्षुभ्यामपि सः अन्धः अस्ति। तस्य मानसिकम् आत्मिकम् अन्धित्वम् अस्ति। पुनः तस्य ये अनुयायिनः सहचारिणः गान्धारी पुत्रादयः, गान्धारी तस्य पत्नी, सा पत्युः अनुमोदनं करोति। यद्यपि सा पतिः अन्धः अतः स्वनेत्रयोः सा पट्टिकां बध्नाति। पतिः यत् सुखं न प्राप्नोति तद् अहमपि न स्वीकरोमि इति तस्य पातिव्रत्यधर्मः श्लाघनीयः। परन्तु पत्युः अथवा पुत्राणामपि ये अत्याचारः तेषां सः विरोधं न करोति। यदा अत्याचाराणाम् अतिरेकः जातः कौरवसभायां राजसभायां, यदा द्रौपद्याः वस्त्रेव हस्तं धृतवान् दुःशासनः, अत्याचाराणाम् अतिरेकः जातः, तदा स्वल्पं सा उक्तवती, न इति न, परन्तु आरम्भतः यदि सः विरोधम् अकरिष्यत् तर्हि कदाचित् एतादृशी दुरवस्था न अभविष्यत्। सा पत्युः अनुमोदनमेव कृतवती। पुनः तस्याः पुत्रः अपि, तेषां नामानि अपि पश्यन्, तत्र सर्वत्र दुर् इति उपसर्गः। दुर्योधनः, दुःशासनः, दुस्सहः, दुश्शलः, दुर्घर्षः
दुष्प्रघर्षः दुर्मर्षणः दुर्मुखः दुष्कर्णः दुर्मदः दुर्विगा दुर्विमोच दुर् सर्वे दुर् इत्युक्ते दुष्टाः येषां भावः कृति अपि दुष्टानाम् इव तादृशी वस्तुतः दुर्योधन इति पदस्य भिन्नः अपि अर्थः विग्रहं वयं कर्तुं शक्नुमः सः योद्धुं यः दुष्करः आसीत् तादृशः यस्य यं जेतुं बहु दुष्करं तादृशः सः तादृशः अपि अर्थः भवितुम् अर्हति परन्तु एतेषां स्वभावं दृष्ट्वा यदि वयं दुर् इति उपसर्गस्य अर्थं पश्यामः तर्हि अत्र दुष्टः इति एव अर्थः करणीयः भवेत् अतः एते सर्वे तस्य पक्षपातिनः धृतराष्ट्रस्य एव पक्षपाती भीष्मद्रोणादयः वस्तुतः ते ज्ञानिनः शूराः तेजस्विनः प्रातस्मरणीयः अपि गुरुः तादृशः परन्तु तेषां पक्षः अनीतिपक्षः अनीतिपक्षीयः आसीत् असत्पक्षीयः आसीत् अतः एतेषां सर्वेषां यत् सामूहिकं पापं तेषामपि अतः ते हन्तव्याः श्रीकृष्णः तु वदति एते मनसि तु अधर्मपक्षीयाः अतः तेषाम् आत्मिकसामर्थ्यम् एव नष्टम् तेषां मनसि तु आसीत् यत् पाण्डवपक्षीयः एव योग्यः इति भीष्माचार्यः अपि बहुवारं कथयति द्रोणाचार्यः अपि तथैव चिन्तयति तथापि ते असत्पक्षम् एव स्वीकृतवन्तः अनीतिपक्षम् एव स्वीकृतवन्तः पाण्डवः सर्वान् अत्याचारान् सोढ्वा ते वनवासं सोढवन्तः अज्ञातवासं सोढवन्तः सर्वाणि वचनानि पालितवन्तः अनन्तरं स्वराज्यं याचितुम् आगतः पञ्चग्रामाः अपि दातुं दुर्योधनादयः सज्जः नासन् सुचक्रौ यावती भूमि तावती अपि दातुं ते सज्जः नासन् केवलं युद्धाय ते युद्धार्थं सज्जः अतः पाण्डवानाम् आत्मबलम् आसीत् एतेषाम् आत्मबलमेव नष्टमासीत् कौरवः अतः श्रीकृष्णः गीतायाम् अग्रे वदति एते तु मया पूर्वमेव निहताः भवान् केवलं निमित्तमात्रं भवत् इति अर्जुनं श्रीकृष्णः वदति अतः एते स्वपापानां स्मरणेन स्वयमेव निहताः आसन् एवं यदि वयम् एतयोः कौरवपाण्डवानां स्वरूपं पश्यामः एतत् युद्धस्य स्वरूपं चिन्तयामः तर्हि युद्धस्य आरम्भे किं भवति तत्र सञ्जयः धृतराष्ट्रं कथयति सः प्रथमं वदति यत् दुर्योधनः द्रोणाचार्यं प्रति समीपम् आगत्य तं रणाङ्गणे या स्थितिः अस्ति तां स्थितिं बोधयति तत्र उपरोधेन सः वदति तव शिष्येण धीमता वस्तुतः पाण्डुपुत्राणां या चमू अस्ति तां चमूं धृष्टद्युम्नेन तस्याः व्यूहः रचितः धृष्टद्युम्नः पण्डोः द्रोणाचार्यस्य पुत्रः द्रोणाचार्यस्य शिष्यः अतः तव शिष्येण धीमता इति उपरोधेन द्रोणाचार्यं सः कथयति तस्य एषः उपरोधभावः एव अस्ति
पाण्डवपक्षीयाणां सेनानीनां नामानि सः कथयति। अत्र शूरा महेश्वासा भीमार्जुन समायुधि इत्यादयः आहत्य 18 पाण्डवपक्षीयाणां सेनानीनां नामानि सः कथयति। तत्र द्रौपदेयः 5 सन्ति, अतः तान् गणयित्वा 18 भवति। द्रौपदेयः के द्रौपद्याः ये पुत्राः, धर्मराजात् जातः प्रतिविन्द्यः, भीमात् जातः श्रुतसोमः, अर्जुनात् श्रुतकीर्तिः, नकुलात् शतानिकः तथा सहदेवात् श्रुतकरः। एतान् यदि वयं गणयामः तर्हि एतादृशान् गणयित्वा पाण्डवानां 18 योद्धारः भवन्ति। तेषाम् उल्लेखम् अर्जुनः आरम्भे करोति। अनन्तरं स्वकीयान् कौरव सेनानीनां सह नामानि कथयति। तत्र भीष्मादयः 7 जनाः सन्ति। तस्मिन् श्लोके तत्र वयं यदि अधुना यद् सामान्यतः गीता अस्ति, तत्र भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सोमदत्तिस्तथैव च। केषुचित् ग्रन्थेषु तत्र पाठभेदः अस्ति, तथैव च स्थाने जयद्रथः अपि अस्ति। अतः जयद्रथः अपि एकः प्रमुखः सेनानी कौरवपक्षीयाणाम् अस्ति। अग्रे 11 अध्याये 34तमे श्लोके तत्र द्रोणं च भीष्मं च जयद्रथं च इति उल्लेखः अस्ति। जयद्रथः अपि प्रमुखसेनानीषु अस्ति। अतः एषः पाठभेदः अपि योग्यः एव, तथापि भवितुम् अर्हति। अतः एतेषां सेनानीनां वर्णनं दुर्योधनः करोति। तत्र कौरवपक्षीयाः भीष्माचार्यस्य नेतृत्वे सन्ति। तथा भीष्माचार्यः कौरवसेनायाः एकं व्यूहं रचयति। पतत्रि इति व्यूहः अस्ति। पतत्रिव्यूहं सः रचयति। तर्हि पतत्रिव्यूहस्य भेदं कर्तुं कश्चन सूचिकारमुखः व्यूहः आवश्यकः। अतः धृष्टद्युम्नः तादृशः वज्र इति व्यूहः रचयति। वज्र इति व्यूहं रचयति। तदर्थं मुखे व्यूहस्य मुखे तादृशः उत्तमः योद्धा आवश्यकः। अतः तत्र भीमं सः योजयति। अतः अत्र अग्रे यदि वयं पश्यामः तर्हि दुर्योधनः वदति अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्। अत्र स्वसेनानी भीष्माचार्यः तस्य सः नामोल्लेखं करोति, परन्तु पाण्डवानां यः सेनानी धृष्टद्युम्नः तस्य उल्लेखं नास्ति, अत्र भीमस्य अस्ति। तस्य कारणं भीमः व्यूहस्य मुखे अस्ति तस्मिन् व्यूहे। अतः सः भीमाभिरक्षितम् इति तत्र वर्णनं करोति। अतः तद् बलं कथम् अस्ति? अत्र अपर्याप्तं पर्याप्तम् इति शब्दपदद्वयमस्ति। तस्य अर्थद्वयमपि भवितुम् अर्हति। यथा पर्याप्तम् इति एतस्य अर्थः पर्याप्तं पूर्णः इति अपि अर्थः भवितुम् अर्हति। सीमितम् इति अपि अर्थः। अपर्याप्तम् अपूर्णम् इति अपि अर्थः भवितुम् अर्हति। असीमितम् इति अपि अर्थः भवितुम् अर्हति। परस्पर विरुद्धः अर्थः। प्रकारद्वयेनापि वयं तस्य अर्थं कर्तुं शक्नुमः। यत् दुर्योधनः चिन्तयति यत् अपर्याप्तम् असीमितम् इति तु अस्ति एव, कारणं 11 अक्षौहिणी सैन्यं कौरवाणाम् आसीत्, 7 अक्षौहिणी पाण्डवानाम् आसीत्। अतः तत् न्यूनमेव आसीत्। अतः अस्माकं भीष्माभिरक्षितम् असीमितम् अस्ति इति अपि सः वक्तुं शक्नोति।
तेषां पाण्डवानां सीमितमस्ति इति अपि वर्तते। परन्तु सः जानाति, अतः सः द्रोणाचार्यस्य उपरोधं किमर्थं करोति? कारण सः जानाति द्रोणाचार्यः भवतु वा भीष्माचार्यः भवतु, एतेषां मनः तु पाण्डवपक्षे अस्ति। बहूनां कौरवसेनानीनां मनः पाण्डवपक्षे आसीदेव। यतोहि यदा श्रीकृष्णः युधिष्ठिरस्य सन्देशं स्वीकृत्य कौरवसभायां गच्छति, तत्र श्रीकृष्णः भाषणं करोति। तद् भाषणं श्रुत्वा सर्वे कौरवसेनानिनः अत्यन्तं प्रभाविताः भवन्ति। ते तस्य अभिनन्दनं कुर्वन्ति। तद् दृष्ट्वा एते दुर्योधनादयः दुःखिताः। अतः ते जानन्ति यद् एते बहवः मनसा पाण्डवपक्षीयः सन्ति एतेषु। अतः सः यद्यपि अस्माकं असीमितं तथापि तद् अपूर्णम् अस्ति इति अपि सूचयति। अपर्याप्तमिति अपूर्णम् इति अर्थमपि वयम् अत्र कर्तुं शक्नुमः। पुनः पाण्डवाः यद्यपि तेषां सैन्यं सीमितं तथापि ते पूर्णः पर्याप्तम् इति तथापि दुर्योधनस्य मनस्थितिं दृष्ट्वा पुनः सः कथं वदति अग्रे, मदर्थे त्यक्तजीविताः। एते किमर्थम् आगताः? मदर्थं त्यक्तजीविताः। मम कृते अत्र व्यक्ति अहङ्कारः अस्ति। पाण्डवपक्षीयाः धर्मार्थम् आगताः सन्ति, न्यायार्थम् आगताः सन्ति, यत् सत्यमस्ति तदर्थम् आगताः सन्ति। परन्तु एते मदर्थे त्यक्तजीविताः इति कौरव दुर्योधनस्य तत्र अहङ्कारः स्पष्टतया दृश्यते। सः अहङ्कारः कौरव सेनायां बहुवारं दृश्यते। यथा भीष्मस्य नेतृत्वे कर्णः युद्धं कर्तुं सज्जः न आसीत्। अतः यावत्पर्यन्तं भीष्माचार्यः सेनानी आसीत् 10 दिनानि, 10 दिनानि कर्णः युद्धात् बहिरासीत्। सः युद्धं न, सर्वे सम्भूय युद्धं न कृतवन्तः। तादृशी स्थितिः पाण्डवसेनायां न आसीत्। एषः सर्व अहङ्कारस्य प्रभावः। परन्तु अत्र श्रीकृष्णः कथमस्ति? श्रीकृष्णः सः न धरी शस्त्र करीमि, अहं शस्त्रं न धरामि इति पूर्वमेव सः प्रतिज्ञां कृतवान्। पुनः सः निष्पक्षः, परन्तु तथापि सः पाण्डवानां पक्षपाती अस्ति। सः निष्पक्षः कथं? यदा अर्जुनः आगतः, दुर्योधनः अपि तदा एव श्रीकृष्णं प्रति आगतः आसीत् साहाय्यं याचितुम्। अर्जुनः श्रीकृष्णस्य चरणयोः उपविशत्, दुर्योधनः शिरसः पार्श्वे उपविशत्। श्रीकृष्णः अर्जुनं प्रथमं पश्यति। अर्जुनः श्रीकृष्णः वदति, अहम् एकस्मिन् पक्षे, मम सर्वं सैन्यम् अपरपक्षे। अर्जुनः तु साक्षात् श्रीकृष्णम् एव याचते। दुर्योधनः प्रसन्नः भवति, सः अधिकं सैन्यं प्राप्नोति। अत्र श्रीकृष्णः अर्जुनं प्रति तथा सः पक्षपाती अग्रे भवति एव। पाण्डवानां सः पक्षं स्वीकृत्य आसीदेव, परन्तु सः निष्पक्ष पक्षपाती इति वर्णनं आचार्य विनोबा भावे तस्य टीकायां करोति। बहु सम्यक् वर्णनं तैः कृतमस्ति तत्र। निष्पक्ष पक्षपाती कथं? यथा सूर्यः, यः सूर्यस्य समीपं गच्छति सः उष्णतां प्राप्नोति, यः सूर्यात् दूरं गच्छति सः न प्राप्नोति। सूर्यः तु स्थिरः एव,
तथैव श्रीकृष्णः स्थिरः एव। अर्जुनः तस्य समीपं गच्छति, अतः तस्य कृपां प्राप्नोति। दुर्योधनः तु दूरे एव तिष्ठति। अतः सः निष्पक्षपक्षपाती इति श्रीकृष्णस्य वर्णनं वयं पश्यामः। पाण्डवपक्षे एते 18 वीराः शङ्खान् वादयन्। कौरवपक्षे तु एकः भीष्माचार्यः है। पुनः भीष्माचार्यः शङ्खं वादयति, सः प्रथमं वादयति, अतः युद्धस्य आह्वानं सः करोति। तदनन्तरं पाण्डवपक्षे प्रथमं श्रीकृष्णः एव शङ्खं वादयति, अनन्तरम् अन्ये वादयन्ति। परन्तु पाण्डवानां यः शङ्खध्वनिः सञ्जयः अत्र वर्णनं करोति, सः ध्वनिः कौरवाणां हृदयानि व्यधारयत्। कौरवाणां हृदयानि तेन ध्वनिना युद्धस्य आरम्भे एव विदारितानि। एवं कौरवपक्षीयः मनसः हतः आरम्भे। अर्जुनस्य अत्र वर्णनमस्ति अग्रे, यत् सः कपिध्वजः इति अपि वर्णनमस्ति। कपिध्वजः इत्युक्ते किम्? अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः। तर्हि कपिध्वजः इत्युक्ते यस्य ध्वजे कपिः हनुमान् मारुतिः अस्ति, तादृशः इति सरलः अर्थः तु अस्ति एव। परन्तु कपि इति पदस्य अन्यः अपि एकः अर्थः। क इत्युक्ते जलं, पिबति, जलं पिबति इत्युक्ते जलम् आकर्षति। सः सूर्यः, अतः सः सूर्यध्वजः इति अपि अर्थः तत्र भवितुमर्हति। एतादृशं सैन्यं यदा अर्जुनः पश्यति, एतादृशः सर्वे कौरव पाण्डव सेनयोर्मध्ये श्रीकृष्णः रथम् आनयति, तदा अर्जुनः बहु उत्साहेन अस्ति आरम्भे। तस्य अर्जुनस्य मनस्थितिं यदि वयं पश्यामः तर्हि एषः आरम्भे अतीव उत्साहेन अस्ति। सः कैर्मया सह योद्धव्यमस्मिन् रणसमुद्यमे इति अहं द्रष्टुम् इच्छामि इति उक्त्वा श्रीकृष्णं कथयति, रथं सेनयोर्मध्ये नयति। परन्तु यदा सः पश्यति, सर्वे आप्तजनाः तत्र सन्ति। भीष्माचार्यः, 16 वर्षीयः अभिमन्यु, ततः आरभ्य 170 वर्षीयः भीष्माचार्यः। कृष्णस्य वयः तु 68, अर्जुनस्य 49। 5 अन्वयाः तत्र सैन्ये आसन्। एतत् सर्वं चित्रं दृष्ट्वा तस्य मनस्थितिः परिवर्तते। या आरम्भे उत्साहे आसीत्, सा विषादग्रस्तः। सीदन्ति मम गात्राणि मुखं च परिशुष्यति, वेपथुश्च शरीरे मे रोमहर्षं च जायते। एतादृशी तस्य अवस्था। सा विषादग्रस्तः। श्लोक 28तः अन्ते 46 पर्यन्तं तस्य एषा या विषादावस्था अस्ति, विषादग्रस्तता अस्ति, तस्य वर्णनमस्ति। अनन्तरम् अन्ते सः दीनः भवति। 2 अध्याये आरम्भे कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वां अधर्मसम्मूढचेतः। कार्पण्यभावेन सः उपहतः, तादृशः कृपणताया। एतादृशः सः दीनः भवति। किं वदति? शिष्यस्तेऽहं शाधि मां त्वां प्रपद्ये, अहं शरणागतः। एतादृशी तस्य दीनावस्था। सः उत्साही, विषादग्रस्तः, अनन्तरं दीनः जातः। एतादृशी अर्जुनस्य मनस्थितिः परिवर्तते। एवं या विषादग्रस्तता तस्य या जाता, तस्य अतीव सुन्दरं वर्णनं यदस्ति, तद् यदि वयं पठामः तर्हि तत्र एकं वयं ज्ञातुं शक्नुमः।
यत् पूर्वस्मिन् पर्वणि भीष्म पर्वणि भगवद्गीता वर्तते तस्मात् पूर्व महाभारते यत् पर्वमस्ति तत् उद्योग पर्व तस्मिन् पर्वणि युद्धस्य सज्जता कथं जाता इति एतस्य सर्वं वर्णनमस्ति तत्र अध्याय 20तः 32 पर्यन्तं संजययानमिति भागः एतेषु अध्यायेषु धृतराष्ट्रस्य आज्ञया तस्य सन्देशं स्वीकृत्य संजयः पाण्डवसभायाम् आगच्छति तत्र पाण्डवान् सः उपदिशति तस्य उपदेशं यदि वयं पश्यामः तस्य तर्कः न कुतर्कः एव तान् कुतर्कान् यदि पश्यामः तर्हि तेषां परिणामः अर्जुनस्य मनसि कथं जातः इति अत्र विषादावस्थायां दृश्यते तत्र संजयः पाण्डवान् उद्दिश्य वदति यत् स्वबान्धवान् हत्वा भवन्तः राज्यं प्राप्तुम् इच्छन्ति एषा राज्यलालसा इति सः वदति भवतां न शोभते भवन्तः तु धर्मशीलाः भवन्तः सज्जनाः अनेन युद्धेन कुलक्षयः भविष्यति भवन्तः कुलक्षयं कुर्वन्ति गुरून् पितामहान् गणन्ति तदपेक्षा भिक्षाटनं वरम् अनन्तरं किं भवन्तः जयं प्राप्य अपि किम् अमरः भविष्यन्ति वा भवतः ज्ञानिनाम् एतादृशी राज्यतृष्णा न उचिता रक्तलाञ्छितान् भोगान् भवन्तः कथं भोक्तुम् इच्छन्ति एतादृशं सः धर्मवचनानि वदति वयं सञ्जयस्य कथनं तथा अत्र अर्जुनस्य कथनम् एतत् युगपत् यदि पश्यामः तर्हि सञ्जयस्य वचनानां परिणामः कथम् अर्जुनस्य मनसि जातः इति दृश्यते अर्जुनः मनसि अन्य पाण्डवेषु तथा परिणामः न जातः परन्तु अर्जुनस्य मनसि तथा परिणामः तर्हि तत्र आरम्भे प्रथमश्लोके धृतराष्ट्रः यः चिन्ताकुलः अस्ति सः अनेन कारणेन अपि चिन्ताकुलः अस्ति यत् स्वप्रयोगस्य परिणामः कथं जातः इति ज्ञातुं सः इच्छति युद्धस्य आरम्भे संजयस्य उपदेशस्य परिणामेन एते मनसा हतप्रभा जाता वा इति द्रष्टुकामः आसीत् धृतराष्ट्रः अतः सः किम् अकुर्वत इति पृच्छति परन्तु संजयस्य वचनानि कपटवचनानि मिथ्याचारस्य वचनम् अधार्मिकाः स्वसमर्थनं कर्तुं धर्मवचनानि वदन्ति तादृशः परन्तु तेन अर्जुनः सम्भ्रान्तः तस्य यदि कानिचित् वचनानि वयं पश्यामः संजयः वदति सोऽहं जये चैव पराजये च नाश्रेयसं नाधिगच्छामि किञ्चित् जयः भवतु वा पराजयः भवतु तर्हि तत्र श्रेयः किम् इति न अवगच्छामि इति संजयः वदति अर्जुनस्य वाक्यं पश्यन् अर्जुनः वचनं पश्यन् न चैतद्विद्मः कतरन्नो गरी यद्वा जयेम यदि वा नो जयेयुः वयं जयेम अथवा अस्मान् ते जयेयुः इति न अवगच्छामि यथा संजयस्य वचनानि तथैव अर्जुनस्य वचनानि सन्ति कथं हि नीचा इव तौष्फुल्ले निर्धर्मार्थं कर्म कुर्युश्च पार्थ इति संजयः वदति भवन्तः दुष्कुलीय सुकुलिनः सन्ति भवन्तः एतत् कर्तुं न अर्हन्ति युद्धं कर्तुम् एतत् अधर्ममेव इति संजयः वदति अर्जुनः अपि तथैव वदति तस्मान् नरः वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् एवं सः वदति धर्मनित्या पाण्डवते विचेष्टा संजयस्य वचनं लोके श्रुता दृश्यते चापि पार्थ महाश्रावं जीवितो चाप्य नित्यं संपश्यत्वं पाण्डवं मां व्यनीनश न चेत् भागं कुर्वोऽन्यत्र युद्धात् प्रयच्छेरंस्तुभ्यम् अजातशत्रो भैक्षचर्या मन्दकवृष्णिराज्ये
श्रेयो मन्ये न तु युद्धेन राज्यं। सा कथयति भवन्तः धर्मशीला धर्मनित्या, अतः भवन्तः एतादृशं सर्वेषां येन कुलनाशः भवेत् एतादृशं नाशं कथं कर्तुम् इच्छति? तदपेक्षया भवन्तः अन्धकवृष्णिराज्ये अथवा वृष्णिराज्ये गत्वा भिक्षाटनं कुर्वन्ति, तदेव धर्मशीलानां कृते योग्यम्। यद्यपि कौरवाः भवद्भ्यः राज्यभागं न यच्छन्ति, तथापि भवन्तः भिक्षाचर्यम् आचरन्ति, भिक्षाटनं कर्तुं सूचयन्ति एषा सञ्जय। एतादृशं कपटवचनं तत्र धर्मवचनानि योजयति। एतादृशं सर्वं सञ्जयस्य यानि वचनानि तस्य परिणामः अर्जुनस्य मनसि जातः। अतः सा विषादग्रस्तः। सर्वाणि अर्जुनस्य वचनानि यदि एतान् श्लोकान् वयं पश्यामः तर्हि अर्जुनस्य याः शङ्काः सन्ति ताः शङ्काः कथं सन्ति? सः वदति पुरतः ये सन्ति ते शत्रवः न स्वजनाः। तेषु केचन रक्तसम्बन्धिनः, केचन विद्यासम्बन्धिनः, केचन हृदयसम्बन्धिनः। केवलं राज्यलोभेन एते हननीया इति कथं योग्यम्? स्वजनान् हत्वा श्रेयः कथं लभ्येत इति तस्य प्रश्नः। आप्त गुरु सुहृज्जनान् हत्वा प्राप्तः विजयः कल्याणं कथं कुर्यात् इति अर्जुनः पृच्छति। स्वजन रक्त लाञ्छितं राज्यं सुखं वा समाहितं कथं कुर्यात् इति अर्जुनस्य प्रश्नः। येषां कृते राज्यं भोगान् सुखम् अस्माभिः प्राप्तव्यं तेव अत्र प्राणान् धनान् त्यक्त्वा युद्धार्थम् आगताः सन्ति, तेषां वधं कथं करणीयः? एतान् हत्वा स्वर्गस्य राज्यमपि मास्तु। केवलं भूमेः राज्यार्थं मारयितुं न इच्छामि, युद्धार्थं सः विरतः भवति। एतान् आततायिनः मारयित्वा पापं लभ्येत इति तस्य प्रश्नः। स्वजनान् हत्वा कथं कोऽपि सुखी भवेत्? लोभेन एते कुलक्षय दोषान् न पश्यन्ति, मित्रद्रोह पातकं न अवगच्छन्ति, परन्तु वयं न जानीमः वा? वयं ज्ञात्वापि कथम् आचरामः इति अर्जुनस्य प्रश्नः। कुलक्षये कुलमुख्याः नश्यन्ति, तेन कुलधर्मः कुलाचारः च नश्यन्ति, अधर्मः विवर्धते, अतः कुलक्षयः न भवेत्। अधर्मस्य वर्धनेन स्त्रियः दुष्टाः भवन्ति, व्यभिचारिण्यः भवन्ति, तेन वर्णसङ्करः भवति, वर्णसङ्करः नरकस्य कारणम्, अतः युद्धं मास्तु। कुलक्षये पितरेभ्यः पिण्डदानं कर्तुमपि कोऽपि न अवशिष्येत, तेन पितॄणामपि अधःपातः भविष्यति इति अर्जुनस्य शङ्का। वर्णसङ्करेण जातिधर्मः कुलधर्मः च नश्यन्ति, तेन नरकः लभ्यते। राज्यलोभ हरि ओम्। काचित् अन्तर्जालसमस्या स्यात् महोदयस्य? न श्रूयते। निर्गतः। हरि ओम्। हरि ओम्। आम् आम् आमां श्रूयते अधुना। मध्ये खण्डितं मध्ये। आम् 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 आमाम् अहं समापयामि एकनिमेषद्वयात्। आम् आम् आमां। तर्हि एतादृश्यः अर्जुनस्य शङ्काः सन्ति। एतत् सर्वम् अर्जुनस्य चिन्तनं यदि वयं पश्यामः तर्हि तत्र त्रयः दोषाः सन्ति। प्रथमः दोषः अस्ति, सा चिन्तयति अहं हन्मि, अहं मारयामि, परन्तु आत्मा कमपि न हन्ति इति न अवगच्छति सः। तत्र द्वितीयः तस्य दोषः अस्ति स्वजनमोहः, परन्तु स्वजनमोहेन स्वधर्मनिष्ठायाः विस्मरणं भवति। स्वधर्मनिष्ठा
तृतीयः दोषः राज्यं सुखार्थम् इति चिन्तयति सा। एषा कर्मविषये अपि अयोग्यता। कर्तव्यपूर्त्यर्थं राज्यम् इति राज्यप्राप्तेः अर्थं सा अत्र विस्मरति। अतः एते मुख्यतः त्रयः दोषाः अर्जुनस्य चिन्तने सन्ति। अतः अग्रिम अध्याये, द्वितीय अध्याये एतेषां त्रयाणां दोषाणां निवारणार्थं प्रथमं सांख्यबुद्धि, अनन्तरं सधर्मनिष्ठा, अनन्तरं योगबुद्धि। एते त्रयः विषयाः तत्र द्वितीय अध्याये कथिताः सन्ति। वस्तुतः उपदेशस्य आरम्भे श्रीकृष्णः कुपितः, सः तं क्लैब्य इति वदति। क्लैब्यं मास्मगमप्पा, तं गालिप्रदानमेव करोति। परन्तु सः अवगच्छति एषः रोगः गभीरः, सामान्य औषधेन एषः रोगः न गच्छति। अतः सः तं बहु अत्यन्तम् उत्तमम् औषधं ददाति। मूलं चिन्तयितुं सः तं प्रवर्तयति। सः उपदेशं कदा करोति? यदा अर्जुनः शरणागतः भवति। शाधिमां त्वां प्रपन्नम्, अहं शरणागतः अस्मि, अहं शिष्यः अस्मि तव इति यदा अर्जुनः वदति, तदनन्तरं सः आत्मतत्त्वस्य चिन्तनं सर्वं वदति। अहं कः, एतत् जगत् किं, मम जगतोः कः सम्बन्धः, एतत् सर्वं सा विवृणोति। अतः एतत् सर्वम् अग्रिमं तस्य भगवद्गीतायां यदि वयं पश्यामः तर्हि अत्र शोकव्याकुलः, शोकार्तः अर्जुनः अस्ति। तथैव स्नेहव्याकुलः, स्नेहार्तः श्रीकृष्णः। शोकग्रस्तः अर्जुनः, परन्तु अत्यन्तिकस्नेहेन अर्जुनः पृच्छति, अनुक्षणं सः उत्तरं ददाति। यत् किमपि पृच्छति तस्य उत्तरं ददाति। अन्येभ्यः कस्मै अपि न दत्तवान् तादृशं ज्ञानमपि सः ददाति, विश्वरूपमपि दर्शयति। अत्यन्तं स्नेहार्तः, स्नेहव्याकुलः श्रीकृष्णः अत्र दृश्यते। अतः एतद् यत् श्रीकृष्णस्य उपदेशः, एषः श्रीकृष्णस्य उपदेशः, तम एतादृशं प्रथम अध्यायस्य पुनः अहं मन्ये द्वितीय अध्यायस्य आरम्भे ये श्लोकाः सन्ति, अर्जुनस्य स्थितिं ये श्लोकाः वर्णयन्ति, तेषामपि एतत् स्वरूपं यदि वयं सम्यक् अवगच्छामः, एतादृश अर्जुनस्य विषादग्रस्तता, दीनावस्थां यदि वयम् अवगच्छामः, तर्हि अग्रिमम् उपदेशमपि वयं सम्यक् अवगन्तुं शक्नुमः इति प्रथम अध्यायस्य विषये एतादृशं चिन्तनम् अस्माभिः कृतम्। अत्र अहं विरमामि। नमस्ते। रेश्मा भगिनी, कृपया धन्यवादं व्याहरतु। आम्। अस्माकं भाग्यं यत् वयं गीताव्याख्यानं सरलसंस्कृतेन श्रुतवन्तः। आङ्ग्लमाध्यमेन, हिन्दीमाध्यमेन, मराठीभाषायां नैकाः भाषासु व्याख्यानानि सन्ति, किन्तु सरलसंस्कृतेन तु कुत्रापि न लभ्यते। अहं तु अद्य प्रथमवारम् एव श्रुतवती। धन्योऽस्मि महोदय। भवतः अनुग्रहं, स्नेहमयं मार्गदर्शनं वयं सर्वे प्राप्तवन्तः। भवते अहं भूरिशः धन्यवादान् व्यहरामि। सर्वेभ्यः श्रोतेभ्यः नमस्काराः, धन्यवादाः च वदामि। शान्तिमन्त्रम् उक्त्वा एतत् कार्यक्रमं समाप्तं भवति इति अपि वदामि। अहं शान्तिमन्त्रं वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।
ओम शांति शांति शांतिः। अग्रिम मासस्य प्रथम शुक्रवासरे पुनर्मिलामः। धन्यवादः, पुनर्मिलामः। धन्यवादः। धन्यवादः। बहु सम्यक् अभवत्। उपक्रम बहु सम्यक् धन्यवादः। श्लाघनीय उपक्रमः। धन्यवादः। धन्यवादः। उपक्रमः। धन्यवादः। धन्यवादः। नमो नमः। पुनर्मिलामः महोदय। रेकॉर्डिंग अस्ति वा?